धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिः ब्रह्मा शिवो मे अस्तु सदाशिवो कैलाशशिखरे रम्ये शङ्करस्य शिवालये। देवतास्तत्र मोदन्ते तन्मे मनः शिवसङ्कल्पमस्तु। अनेन एकादशवाररुद्राभिषेकेन भगवान् सर्वदेवात्मकः श्रीकण्ठाभिषेकः सुप्रीतः सुप्रसन्नो वरदो भूत्वा आदित्यात्मकः श्रीरुद्रः सुप्रीतः सुप्रसन्नो वरदो भूत्वा अस्य यजमानस्य सह कुटुम्बस्य क्षेमश्चैत्यभीत्य विजयायुरारोग्यैश्वत्यादीनाम् अभिवृद्धिप्रदः आचन्द्रार्कवंशाभिवृद्धिप्रदः यतोप्यधिकमहदैश्वत्यावाप्तिप्रदः निरोगाः निरुपद्रवाः आड्याः आन्दनाः सर्वे दयालुवाः परस्परं प्रीतिवन्ताः भगवद्भक्तिवन्ताः शतवर्षजीविनश्च भूजादिरिति भवन्तो महान्तो न गृह्णन्तु। सर्वे जना सुखिनो भवन्तु, समस्त सन्मङ्गलानि सन्तु, सत्यायेता आशिषः सन्तु।